ओम श्री परमात्मने नमः अथ त्रयोदशोऽध्यायः क्षेत्र क्षेत्र क्षेत्रज्ञ विभाग योगः श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेति तम् प्राहुः क्षेत्रज्ञ इति तद्विदः क्षेत्र क्षेत्रज्ञञ्चापि मा विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयो ज्ञानं यत्त ज्ञानम् मम तत्क्षेत्रै यच्च यादृक् च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतु मद्भिर्विनिश्चित महाभूतान्यहंकार बुद्धिर्व्यक्तमेव च इंद्रियाणि दशैकञ्च पंच चेन्द्रिय गोचराः इच्छा द्वेष सुखं दुःखं संघातश्चेतना धृतिः एतत् क्षेत्रम् समासेन सविकारमुदाहृतम् अमानित्वमदम्भित्वम् अहिंसाक्षान्तिराजवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियाथेषु वैराग्यम् अनहङ्कार एव च जन्ममृत्युजराव्याधिदुःखदोषानुदर्शनम् असक्तिरणभिष्वङ्गः पुत्रदारगृहादिषु नित्यम् च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक् तिरव्यभिचारिणि विविक्तदेशसेवित्वम् अरतिर्जनसंसदिः अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानै ज्ञेयै यत्

सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् असक्तम् सर्वभृच्चैव निर्गुणम् गुणभोक्तृच बहिरन्तश्च भूतानाम् अचरञ्चरमेव च सूक्ष्मत्वात्तम् तदविज्ञेयम् दूरस्थं चांति केचतत अविभक्तं च भूतेषु विभक्तमिवचस्थितं भूतभर्तृचतज्ञेयम् गृषेष्णो प्रभो विष्णुच ज्योतिशामपितज्योतिहि तमसपरमुच्यते ्येयज्ञानगम्यम् हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञानम् चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिम् पुरुषं चैव विध्यनादि विकारांश्च गुणांश्चैव विद्धि प्रकृति संभवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः भुंते प्रकृति जान गुणान कारणं पुनः संगोष्य सदा सद्योनि जन्मसु उपद्रष्टानुमंता च भक्ता भोक्ता महेश्वरः परमात्मीति चाप्युक्तः देहेस्मिन् पुरुषः परः यौवेति पुरुषम् पुरुषं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् तत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तम् परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति समम् पश्यन् हि सर्वत्र समवस्थितमीश्वरम् न हि नस्त्यात्मनात्मानम् ततो याति परांगतिं प्रकृत्यैवच कर्माणि रियमानानि सर्वशः यः पश्यति तथात्मानं अकर्तारं स पश्यति यदा भूत पृथक् भावं एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तथा अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्याद् आकाशन्नोपलिप्यते सर्वत्र अवस्थितो देहे तथा आत्मनोपलिप््यते यथा प्रकाशयत् एकः कृष्णलोकमिमम रविहि क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरज्ञानचक्षुषा भूतप्रकृतिमोक्षम् च एद् एवि दु, दुर्यान्ति ते परम् ओ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्र ओम श्री परमात्मने नमः अथ चतर्दशोध्याय गुणत्रय विभाग श्री भगवाच परम भूय प्रवक्ष्यामि ज्ञानाज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये व्यथन्ति च मम यो निर्महद्ब्रह्म तस्ंगधामम्यहम संभव सर्वूता भारत सर्वोनिशु कौंते मूर्त संभव ब्रह्म मह योनि अहम बीज प्रद पिता स्रज म इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्वम् निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रागात्मकौ विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तमस्त्वज्ञानजौ विद्धि मोहनम् सर्वदेहिनाम् प्रमादालस्य निद्राभिः तन्निबद्नाति भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमाव्रत्य तु तमः प्रमादे संचययुतः रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव मः सत्त्वम् रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानै यदा तदा विद्याद् वृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते निवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरुनन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयै यातिदेहभृत् तदोम विदा लोकान, अमलान प्रतिपद्यते प्रलयं गत्वा कर्म संगिशु जायते तथा प्रलीनस्तमसि स्तमसी मूढ़ जायते कर्म सुतु सात्क निर्मलं फल राजसस्तु फलन् दुःखं अज्ञानं तमस्फलम् सत्वात् संजायते ज्ञानं रजसो लोभ एवच प्रमादमोहौ तमस्ह भवतो ज्ञानमेवच गच्छन्ति सत्वस्थाः मध्ये तष्ठन्ति राजसाः जघन्यगुणवृत्तिस्थाः अधो गच्छन्ति तामसाः गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च गुणेभ्यश्च परौ वेति मद्भावं सोऽधि गच्छति गुणनीतातीत देह सभवान् जन्म मृत्युजरा दुख विमुक्त मृतमश्नुते अर्जुन उवाच गुणानीतान अतीतो भवति प्रभो हिमाचार कतं त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टिसम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचाल्यते न्त इत्येव योऽवतिष्ठति निङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाङ्क्षनः तुल्यप्रियाप्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ओ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रय विभाग योगो नाम चतुर्दशो अध्यायः ओम श्री परमात्मने नमः अथ पञ्चदशो अध्यायः पुरुषोत्तम योगः श्री भगवानुवाच ऊर्ध्वमूलमधशाखं अश्वत्थं प्राहुरव्ययम् चंदाम से यस्त वेदस वेद विधश्चं प्रसृता शाखा गुण प्रवृद्धय प्रबा अधश्च मूलासता कर्माबधी मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च चा सम्प्रतिष्ठा अश्वत्थमेनम् सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चत्वा ततः तत्परिमार्गितव्यं यस्मिन् गता भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैः गच्छन्त्यमूढाः

प्रकृतिस्थानि कर्षति शरीरैर्यवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृही त्वैतानि सयाति वायुर्गन्धानि वाशयात् रस रसनङ्घ्राणमेव च मनश्चायं विषयानुपसीवते उत्क्रामन्तं स्थितौ वापि भुञ्जानौ वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनम्

गामाभिष्यच भूतानि धारयाम्यह मोचसा उष्णामि चौषधिर् सोमो भूत्वा अहो वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः वचाम्यन्नम् चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनम् च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृदविदेव चाहम् द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षर सर्वाणि भूतानि कूटस्थो उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मीत्युदाहृतः यो लोकत्रयमाविश्य विभर्त्यव्यय ईश्वरः यस्माक्षरमतीतोहम् अक्षरादपि चोतमह अतोस्मि लोके वेदे च रथितः पुरुषोत्तमः यो जानाति पुरुषोत्तमं स सर्वभावेन भारत इति गोह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् ऋतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायायोगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः